ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिकादेव्यै क्षेपणास्त्रानुग्रहं कुरु कुरु स्वाहा। श्रीं क्लीं क्लीं सप्तशतिचण्डिके स्वाहा। ॐ ह्रीं क्लीं ॐ वं वैं वैं मृतसञ्जीविनी विद्येयमुत्तमुत्तोभ्यमुत्तोभ्यः क्रीं ह्रीं क्लीं ॐ स्वाहा। ॐ क्रीं क्लीं क्लीं ॐ क्षोभय मोहय मुख्ये मुख्यया स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भवते कृतमया श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ नमो भवते कृतमया श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ विश्वेश्वर्ये नमः स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ जगद्धात्रे नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ श्री संहारकारुण्ये नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ नेत्राय नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ भगवते नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ अतुल्यायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ स्वाहायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ स्वधायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ वषट्कारायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ स्वरात्मकाय नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ सुधायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ अक्षरायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ नित्यायै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ त्रिकामत्रात्मकाय नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ अर्धमात्रस्थितायै नमः स्वाहा। ॐ आगच्छागच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ विशेषदानन्ताय नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ सन्ध्यायै नमः स्वाहा। ॐ आगच्छ आगच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय। ॐ आं यं क्षरां यमसों क्रों येहि आगच्छागच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा। ॐ सावित्रीदेव्यै नमः स्वाहा। ॐ आगच्छागच्छायै ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं शरां हुं यं सों द्रौं येहि आगच्छ पंचवक्त्राणमन्ताय स्वाहा ओम जनन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं शरां हुं यं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम परायै नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं शरां हुं यं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम विश्वधारण्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं शरां हुं यं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम विश्वसृष्टे नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं शरां हुं यं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम विश्वबालयित्रे नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम विश्वस्ते नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम सृष्टिरूपाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम स्थितिरूपाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम समृद्धरूपाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम जगन्मयाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महाविद्याय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महामायाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महामेधाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा महास्मृत्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महामोहाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महादेव्यै नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महेश्वर्यै नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम सर्वप्रकृत्यै नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम गुणत्रय विभागिन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम कालरात्रि देवी नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम महारात्रि देवी नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचमदाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं सों द्रौं येहि आगच्छ गच्छ पंचवक्त्राणमन्ताय स्वाहा ओम मोरात्रिये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा। ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम दारुणाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम श्रीये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम ईश्वर्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम ह्रीये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम ह्रीये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम बोधराक्षणाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम मंत्राय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम श्रीये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम तुष्टिये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम शान्तिये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम शान्तिये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम कड्डिन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम शूलिन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम घोराय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम गदिन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम चक्रिन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम सिंहिन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम चामुण्डये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम वाणिज्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम मुसुन्ये नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम मृगायुधाय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम सौम्याय नमः स्वाहा ओम आगच्छ गच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचपत्राय श्रीरामदूताय ओम आं यं चरां हुं कं सों क्रों ये आगच्छ गच्छ पंचवक्त्रां मंत्राय स्वाहा ओम सौम्यतराय नमः स्वाहा ओम आगच्छ गच्छ। ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम राम जं जराम हुं जं त्रौं त्रौं जय आगच्छ आगच्छ पंचवक्त्रामन्ताय स्वाहा ओम अतिसुंदरी देवी नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम परमेश्वर्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम सर्वदेव शरीरजायै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम शम्भुतेजो मुखे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम यां यतेजिके सिंहे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम विष्णुतेजो बाहुवे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम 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 यत्तरिक्माय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम त्वं यत्तरिक्माय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम इंद्रवज्राय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम विष्णुतेजो बाहुवे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम त्वं यत्तरिक्माय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम इंद्रवज्राय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम जगात्रेण भव स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम भूनितम्बाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ब्रह्मदेवताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा अर्कदेवतां गिरिये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम कुबेरनासिकाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऋचावचदन्ताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम वामदेवत्रिणीराय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम साञ्जप्रभे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा अनिलतेजश्रवणाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम समस्त देव तेजोराशि समुद्भवाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं चरां हुं चं सौं क्रौं जय आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम शिववागिन्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीराम। मुखाय ओम आं यं श्रां ओं तमसों क्रों ह्रीं प्रागच्छ पंचवक्त्राणं स्वाहा ओम शिववाहिन्यै नमः स्वाहा ओम दिशाभ्यक्त्रों क्रियायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम क्रीडीं ताम्बरायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम चौदासे नमः नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम दिग्बाहुभुज सहस्राय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम अनाय स्वाहाय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम सुरहर्षे स्तूयमानायै नमो नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम जगन्मात्रे नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम अरुणरोचनाय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम महिषासुरहन्त्रे नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम निःशेष देवगण शक्ति समूह मूर्तये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम अखिल देव महर्षि पूज्यायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम अंबिकायै नमः स्वाहा ओम आगच्छागच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम चण्डिकायै नमो नमः स्वाहा ओम आगच्छागच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम सुप्रधानमवरे सुचियं श्रीये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम भवात्मनमवरे लक्ष्मीदेवी नमो नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम कृतादयां नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम सदां श्रद्धायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम कुलजन प्रभावचलस्थायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम अचिन्त्यरूपाय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम अद्वीर्याय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा ओम असुरक्षयकारिण्यै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं श्रां ओं तमसों क्रों ह्रीं आगच्छागच्छ पंचवक्त्राणं स्वाहा। ஓம் அத்புத ஸ்வாஹா ஓம் ஆதித்யாவிச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ தேவந்தாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் சமஸ்த ஜெகதாம் ஹேதவே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவக்ராய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் திரிகுணாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவக்ராய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் தோஷே அஜாதாயை நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் ஹரீராதித்யபராய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் சர்வாஸ்ரீயாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் பரமபுருஷே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் ஆத்யாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் கேதுவே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் அவசிந்தி மகாவர்த்தாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் வித்யாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் பகவத்யே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் பரமாதேவியே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் சப்தாத்மகாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் சுல்லிகுதிகாம் ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் த்ரியே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் வார்த்தாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் பரமாத்மஸ்ரே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் மேதாய நமः ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் துர்காய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் சித்தாபவசாகர வீரபட ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் அசங்காய நமः ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் ஸ்ரீயே நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா ஓம் நமோ பகவதே பஞ்சவதனாய ஸ்ரீராமதூதாய ஓம் ஆம் யம் சராம் ஹும் சமசோம் க்ரம் ஏஹி ஆகச்சாகச்ச பஞ்சவக்ரான் ஸ்வாஹா ஓம் கைடி பாரகுட்டாத் வாசாய நமः ஸ்வாஹா ஓம் ஆகச்சாகச்சாயம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே ஸ்வாஹா. ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम गौरी देव्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम शशिमौळि प्रतिष्ठाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम अशेषचिन्तविधारण्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा दारिद्र्ये दुःखभयहारण्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम सर्वोपकारकारणाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम सदार्थिताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम सुरसंग नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम दिव्यनन्दन पुष्पार्चनाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम दिव्यदूषधूपदाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम जगदां धात्रे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम रत्नादशमुख्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम जगत्त्रैदेव्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम लोकानां उपकारिण्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम देव्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम महादेव्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम शिवाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ऋक्कुरुख्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम रुद्राय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम रौद्राय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम नित्याय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम गौरी देव्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम धात्र्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पंचवक्त्र हनुमन्ताय स्वाहा ओम ज्योत्स्नाय नमः स्वाहा। ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम ईश्वरूपे नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम सुखाय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम कल्याण्ये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम रणतामुद्धे नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम सिद्धे नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम कूर्माय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम नैऋत्ये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम भूवरदालक्ष्मी देव्यै नमः स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम सर्वाण्ये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम दुर्गायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम दुर्गापाराय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम पाराय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम सर्वकारुण्ये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम ख्यात्रिये नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम कृष्णाय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम धूम्राय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम अति सौम्याय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम अति रौद्राय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम जगत्प्रतिष्ठायै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम देव्यै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम कुर्स्यै नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा ओम नमो भगवते पंचोदराय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छागच्छ पंचवक्त्रमन्ताय स्वाहा ओम सर्वभूतेषु विष्णुमाये विष्णुप्रदाय नमः स्वाहा ओम आगच्छागच्छाय ह्रीं क्लीं। चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवदनाय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्रहस्ताय स्वाहा। ओं सर्वभूतेषु ख्यातरामधारायै नमो नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवदनाय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु बुद्धिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु नेत्रारूपसंस्थायै नमः स्वाहा। ओम आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु क्षुधारूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु छायारूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु शक्तिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु तृष्णारूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु शान्तिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु जातरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु लज्जारूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु शान्तिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु श्रद्धारूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु शान्तिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु लक्ष्मीरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु मृत्युरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु स्मृतिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु दयारूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु तृष्टिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु मातृरूपसंस्थायै नमः स्वाहा। ओम आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्र हनुमन्ताय स्वाहा। ओं सर्वभूतेषु भ्रान्तिरूपसंस्थायै नमः स्वाहा। ओं आगच्छ गच्छ ऐं क्लीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा। ओं नमो भगवते पंचवक्त्राय श्रीरामदूताय ओं आं यं श्रां हुं चं सौं क्रों देवी आगच्छ गच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम इंद्रियाणामधिष्ठात्री नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम भूतेषु सततव्याप्ताय नमो नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम चित्रूपाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम शुभहेतवे नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम कौशिक्ये नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम कालिकादेवी नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम भगवत्यै नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम रुद्राय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम हुंकार भस्मीं कुरुत धूम्रलोचनाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम कालिकादेवी नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भोगे विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम करालरुद्राय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम अशिवासिन्ये नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम विचित्रघट्टाङ्गधराय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम वनमाला विभूषणाय नमो नमः स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम दीपचर्मणाधीनाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम कृष्णमांसभैरवाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम अग्निस्तारवदनाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम सिंह लालन भीषणाय नमो नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम रक्तनयनाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम नादगुरुदधिमुखाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम दर्शनोत्तराय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम चामुण्डाय नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं चमसों क्रों ये आगच्छागच्छ पंचवक्त्रानुमन्ताय स्वाहा। ओम शिवदूत्यै नमः स्वाहा। ओम आगच्छागच्छाय श्रीं क्लीं चामुण्डाय विच्चै स्वाहा। ओम नमो भगवते विष्णुराय श्रीरामदूताय। ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम रक्तबीजहन्त्रे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम निशुम्भ सुम्भनेत्रे नमो नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम कात्यायन्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम अं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम रसनाभ्यराय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम अं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम अखिल जगन्मात्रे नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम विश्वेश्वर्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम चराचरेश्वर्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम जगदाधारभूताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा ओम महेश्वरंस्थिताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम अपां स्वरूपस्थिताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम अलङ्गवीर्याय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम वैष्णवी सिद्धि नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम अनन्तवीर्याय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम विष्णुबीजाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम परमाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम मुक्तिमुक्तिप्रदायिन्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम स्वर्गावर्गदाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम कलाकाष्ठाद्रूपाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्र हनुमन्ताय स्वाहा ओम परिणामप्रदायिन्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम विश्वामृतशक्त्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम सर्वमङ्गलमाङ्गल्याय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय श्रीरामदूताय ओम आं यं श्रां हुं क्रमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्राणहन्ताय स्वाहा ओम शिवाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ह्रीं स्वाहा ओम नमो भगवते पञ्चमदलाय। श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम सर्वार्थसाधकाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भूते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम शरण्याय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम त्र्यंबकाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम देव्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम सृष्टि स्थिति विनाशानां शक्तिभूतये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम सनातन्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम गुणास्त्रियाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम गुणमयाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम शरणागत धीरार्थ परित्राण पारायणाय नमो नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम सर्वस्यार्तिहराय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम हंसयुक्ति विमानस्थाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम सात्यसूत्रकमण्डल्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम कौस्तुभक्षिताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम ब्राह्मण्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम त्रिशूलचन्द्राय धराय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम महावृषभवाहिन्यै नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम महाऐवर्याय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम महेश्वर्ये नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम मयूरपुत्रावताय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम महाशक्तिधराय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम अनघाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम कौमारी रूप संस्थानाय नमः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ह्रीं स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों क्रों ये आगच्छ आगच्छ पञ्चवक्त्रणमन्ताय स्वाहा ओम शङ्खचक्रगदा सारङ्गृहीत परम आयुधाय नमो नमः स्वाहा ओम नमो भगवते पञ्चवदनाय श्रीरामदूताय ओम आं यं श्रामं तमसों आदित्यः पंचवक्त्रमन्ताय स्वाहा ओम गरुडोपसंस्थाय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं ओम आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम ऐं गणेशाय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं ओम आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम ऋतो ब्रह्मास्त्राय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं ओम आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम राम स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं ओम आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम सदाख्यं मंत्रे नमो नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं ओम आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम त्रैलोक्यप्राणसहिताय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम नारसिंहे नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम किरीटिन्ये नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्रमन्ताय स्वाहा ओम महावज्राय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम सहस्र नैनोज्ज्वलाय नमो नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवदनाय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम मृतप्राणहराय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम गजराजोपरस्थिताय नमो नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम इंद्राय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम शिवदूती स्वरूपाय नमः स्वाहा ओम आगच्छागच्छाय देवे चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम अतदैत्य महाबलाय नमो नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम घोररूपाय नमः स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम महारामाय नमः स्वाहा ओम आगच्छागच्छा ऐं ह्रीं क्लीं चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम दंष्ट्रा करालवदनाय नमो नमः स्वाहा ओम आगच्छागच्छाय क्लीं चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम शिरोमाला विभूषणाय नमः स्वाहा ओम आगच्छागच्छाय क्लीं चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम मुण्डमदनाय नमः स्वाहा ओम आगच्छागच्छाय क्लीं चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम मेधाय नमः स्वाहा ओम आगच्छागच्छाय क्लीं चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा ओम सरस्वत्यै नमः स्वाहा ओम आगच्छागच्छाय क्लीं चामुण्डाय विद्महे स्वाहा ओम नमो भगवते पंचवक्त्राय श्रीरामदूताय ओम आं यं शरणं आगच्छागच्छा पंचवक्त्र हनुमंताय स्वाहा।